आस्युः इति आशास्महे। मुदिताः तु अस्माकं दर्शकाः भविष्यन्ति गीतानुवाद स्पर्धा परिणामम् अपि श्रुत्वा। तर्हि संगीतप्रियेभ्यः अस्मत् दर्शकेभ्यः अधुना अस्ति गीतानुवाद परिणाम संसूचन समयः। दर्शकाः जीवन से भरी तेरी आँखें इत्येतस्य गीतस्य विशुद्धं मौलिकानुवादं कृत्वा गीतानुवाद स्पर्धां विजयते अद्य गुरुग्रामस्थः डॉक्टर सी आर नागपाल वर्यः। स्वमधुर स्वरेण च एतत् गीतं स्वरांकितवान् मुंबईस्थः दत्तात्रेय मेस्त्रीः। जीवनेन भृते तावकेन यने विवशी कुरुतो जीवनस्य कृते जीवनस्य कृते सिंधवोपि तृषितास्तिष्ठन्ति त्वद्रूपरसपानस्य कृते पानस्य कृते जीवनेन भृते तावकेन यने। चित्रं किं निर्मातु कश्चित् कां कश्चित् लिखितु त्वयि कविता रंगेषु छन्दसु आवेष्टा रंगेषु छन्दसु आवेष्टा रीत्या कया यति सुन्दरता सुंदरता स्फुरणं एकं त्वं हृदः कृते श्वासः एको जीवनस्य कृते जीवनस्य कृते जीवनेन भृते तावकेन यने। शोभनम् सर्वेभ्यः अस्मत् पक्षतः वर्धापनानि। दर्शकाः प्रयासाः न कदा अपि अवरुद्धाः भवेयुः, अत एव तु नित्यं नूतनगीतानि प्रस्तूयन्ते अस्माभिः गीतानुवादस्पर्धा निमित्तम्। यथाशक्यं यथासामर्थ्यं च कृतान् अनुवादान् आस्वाद्य वयं सदा एव आनन्दिताः भवामः। तावत् पुनः गीतानुवादरसम् आस्वादयितुं प्रस्तुतमस्ति नूतनं चितं गीतमेतत्। चलते चलते मेरे ये गीत याद रखना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। एतस्य गीतस्य गेयतानुकूलम् अनुवादं कृत्वा अस्य मासस्य अन्तिमदिनाङ्कं यावत् प्रेषणीयम्। प्रियदर्शकाः, अधुना तु आगता प्रयाणवेला। तावत् पुनः अग्रिमे सप्ताहे वार्तावल्याः अभिनवम् अङ्कम् आदाय उपस्थिताः भविष्यामः। तावत् भवेत् सर्वेषां मङ्गलम्। नमो नमः। मधुवं सौरभ्यं श्वासेषु बाहोः सरसिज कोमलता किरणानां तेजो वैवदने किरणानां तेजो वैवदने मृगाणां हि त्वयि चञ्चलता चञ्चलता आञ्चलिकस्तेऽपि तन्तुरलं विदस्य हितस्यूतस्य कृते स्यूतस्य कृते जीवनेन भृते तावकेन यने विवशी कुरुतो जीवनस्य कृते जीवनस्य कृते सिंधवोऽपि तृषितास्तिष्ठन्ति त्वद्रूपरसपानस्य कृते पानस्य कृते।